नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। अद्वैत सिद्धि ग्रंथम आदाय अद्य आरभ्य एकमास पर्यन्तेन कालेन यावान् भागः अध्यापयितुं शक्यते तावान् भागः अध्यापनीयः इति इमम् अभिप्रायं मनसि निधाय इयं कार्यशाला आयोजिता वर्तते। अहं च अत्र तद्व्याख्यातृत्वेन उपस्थितः अस्मि। गुरूणाम् अनुग्रहेण यथामति इमं ग्रन्थम् अद्य आरभ्य व्याख्यास्यामि। ह्यः स्वामिचरणैः अद्वैत सिद्धान्तस्य तत्त्वम् उक्त्वा अस्माकम् अनुग्रहः कृतः। ततः परम् अस्मद्गुरुचरणैः प्रसन्न गंभीर वाक्यैः अस्य ग्रन्थस्य उपक्रमः प्रदत्तः। इतः परमपि मिथ्यात्व सिद्धान्तम् अधिकृत्य कश्चन उपक्रमः अपेक्ष्यते, परन्तु सः अद्य न उच्यते। अद्य तु इदानीं ग्रन्थ एव आरम्भणीयः इति मनीषया अहं प्रवृत्तः अस्मि। मध्ये यदा मिथ्यात्व अनुमानं प्रति वयं प्रविशामः तस्मिन् समये अस्य मिथ्यात्व सिद्धान्तस्य साररूपेण पुनरपि एकम् उपक्रमं दत्वा अनन्तरं विचारम् उपस्थापयिष्यामि ग्रन्थक्रमेण। तथा च ये अस्य श्रोतारः उपस्थिताः भवन्ति तान् सर्वान् स्वागतीकृत्य अस्य च समायोजकान् अभिनन्द्य सर्वान् ज्येष्ठान् सम्प्रणम्य इदानीं ग्रन्थः समारभ्यते। तत्रादौ मङ्गलश्लोकः। मायाकल्पितमातृतामुख मृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकः श्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः इति। अनेन श्लोकेन अस्य शास्त्रस्य अथवा अस्य ग्रन्थस्य विशिष्य अस्य ग्रन्थस्य विषयः प्रयोजनं च उपस्थाप्यते। सामान्यतस्तु अद्वैत सिद्धान्तं सर्वे जानन्ति एव इति मनीषया अहं व्याख्यानं कुर्वन् अस्मि। अन्यथा सर्वांशेन यदि निरूपणीयं तर्हि अस्माकं चिकीर्षितः अंशः ग्रन्थभागः नैव समापयितुं शक्यते। तस्मात् भवन्तः सर्वेपि अद्वैत सिद्धान्तं
जानन्त्येव इति मत्वा अहं व्याख्यानं कुर्वन् अस्मि। विशिष्य अत्र तर्कशास्त्रसम्बन्धिनः शब्दाः यदा यदा आगच्छन्ति तदा तदा तस्य अपेक्षितं विवरणं कृत्वा अहं पाठयितुम् इच्छामि। यावत् शक्ति वेगेन ग्रन्थाः अग्रे नेयः इति चिन्त्यते। तत्र पुनः पुनः कथनं तु नापेक्ष्यते। सकृत्कथनेनैव ये पुनः पुनः श्रोतुम् इच्छन्ति यन्त्रद्वारा तत्र पुनः श्रोतुं शक्नुवन्ति। यतः यद्यदुच्यते सर्वं यन्त्रे तिष्ठत्येव इति कृत्वा पुनः पुनर्वक्तव्यं नास्ति। तस्मात् एकवारम् उक्त्वा पङ्क्त्यर्थम् एकवारम् उक्त्वा अग्रे अग्रे गमिष्यामि। मायाकल्पितमातृतामुख मृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकः श्रुतिशिखोत्थाखण्डधीगोचरः एतत्त्रयं कस्य विशेषणं? विष्णुः इत्यस्य विशेषणं। विष्णुः मोक्षं प्राप्त इव स्वयं विजयते। स्वयं विजयते इत्युक्ते सर्वोत्कर्षेण विराजते। मुक्तस्य यः सर्वोत्कर्षः नाम कः इत्युक्ते स्वप्रकाश चैतन्यस्वरूपेण अखण्ड आनंद अवबोधात्मना अवतिष्ठते इति वेदान्तरीत्या अर्थो वक्तव्यः। विष्णुः इत्युक्तं विष्णुः मोक्षं प्राप्त इव स्वयं विजयते इत्यस्ति। विष्णुरिति शब्दः परमात्मनि प्रयुज्यते। भगवति नारायणे रूढः शब्दः। सः मोक्षं प्राप्तः विजयते इत्यस्य कोऽर्थः इति शङ्का भवति। तत्र वक्तव्यं यद्यपि विष्णुशब्दस्य रूढिः भगवती नारायणे अस्ति परन्तु स च रूढार्थः नात्र सङ्गच्छते इति कृत्वा रूढार्थं परित्यज्य विष्णुशब्दस्य जीवः इत्यर्थो वक्तव्यः। जीवस्य खलु मोक्षः पुरुषार्थो भवति। तत्त्वज्ञानेन मोक्षं प्राप्य विराजते इत्युक्ते स तु भगवतो नित्यमुक्तत्वात्। तस्मात् जीव एव तथा। एवञ्च विष्णुशब्दस्य रूढार्थं परित्यज्य अत्र यौगिकः अर्थः आश्रियते इति ज्ञातव्यम्। यौगिकः अर्थः कः? अत्र अवयवार्थः कः इत्युक्ते व्यापकः इत्यर्थः। व्यापकः जीवस्यापि विभुत्वम् अस्ति, व्यापकत्वम् अस्ति। विषुर्व्याप्तौ इति धातोः औणादिक नुप्रत्ययान्तशब्दः अयं विष्णुः इति। एवञ्च व्याप्त्यर्थकः अयं धातुः इति कृत्वा विष्णुशब्देन व्यापकं जीवस्वरूपम् उपस्थापयितुं शक्यते अवयवार्थमादाय। तर्हि किमर्थम् एवं रूढं पदं प्रयुज्य क्लेशः उत्पाद्यते? जीवपदमेव प्रयोक्तव्यम् आसीत् आचार्येण। मोक्षं प्राप्तैव स्वयं विजयते जीवो विकल्पोज्झितः इति लिखितुं शक्यमासीत्। वृत्तभङ्गोऽपि नास्ति इति स्थिते सत्यं सत्यं। तथापि किमर्थम् आचार्यः विष्णुशब्दं प्रयुङ्क्ते इत्युक्ते जीवपरमात्मनोरैक्यं सूचयितुम् इति। यतोहि रूढार्थस्य तु उपस्थितिः अवश्यं भवत्येव। सः अर्थः अत्र न सङ्गच्छते इति ज्ञात्वा अनन्तरं यौगिकार्थः स्वीक्रियते। एवञ्च उपस्थितिमात्रेण तस्य यद्यपि वाक्यार्थविधया न लभ्यते तथापि तत् सूचयितुं शक्यते। एतस्य शास्त्रस्य प्रमेयं जीवब्रह्म ऐक्यं सूचयितुं शक्यते इति विष्णुपदं प्रयुङ्क्ते आचार्यः। एवञ्च मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। मोक्षं प्राप्तः विजयते। मोक्षं प्राप्तः इति वक्तव्ये मोक्षं प्राप्त इव इति किमर्थम् उच्यते? वस्तुतः मोक्षं न प्राप्यते वा? मोक्षः न प्राप्यते वा इत्युक्ते न प्राप्यते इत्येव। अस्माकं सिद्धान्तानुसारेण मोक्षो नाम वस्तुतः अलब्धस्य कस्यचित्
प्राप्तिः इति न, किन्तु मोक्षस्य शुद्ध आत्मस्वरूपत्वात् शुद्धस्य आत्मनः इदानीमपि सत्वात् मोक्ष प्राप्यते इत्यस्य कोऽर्थः इत्युक्ते न प्राप्तः इत्येवम् आरोपितस्य भ्रमस्य स्वात्मनि अमुक्तत्व भ्रमस्य निवृत्तिमात्रम् कंठगत विस्मृत मालान्यायेन इति शास्त्रकाराः दृष्टान्तं वदन्ति। कंठे विद्यमानैव माला नष्टा इति यस्य भ्रमो जातः स च पुनः अन्यस्य उपदेशवशात् माला कंठे एव वर्तते इति यदा जानाति तदा नूतनां मालां प्राप्नोति इति नास्ति, विद्यमानामेव मालां तत्रैव विद्यमानाम् अवगत्य कृतकृत्यो भवति, कृतार्थो भवति, आनन्दी भवति इत्यस्ति। तद्वदेव मोक्षस्यापि अत्यन्तम् अप्राप्तस्य प्राप्तिः इति न इत्येतत् सूचयितुं मोक्षं प्राप्त इव इत्युक्तम् इति। एवञ्च विकल्पोज्झितः विष्णुः विकल्पान् सर्वान् परित्यज्य संसार विभ्रमान् परित्यज्य मोक्षं प्राप्त इव विष्णुः जीवः विजयते इति अन्तिमपादस्य अर्थो वर्णितः। स च कीदृशः आसीत्? यः अमुक्तत्वेन आत्मानं मन्यते तस्य खलु मोक्षः पुरुषार्थो भवति। तस्मात् अमुक्तत्वेन जीवः आत्मानं मन्यते इति प्रथमतः वक्तव्यम्। तदर्थम् आद्यं विशेषणं मायाकल्पितमातृतामुखमृषाद्वैतप्रपञ्चाश्रयः विष्णुः मोक्षं प्राप्त इव स्वयं विजयते इति। मायाकल्पितः मातृतामुखः यः द्वैतप्रपञ्चः, द्वैतप्रपञ्चः इत्यस्य विशेषणं मायाकल्पितत्वं मातृतामुखत्वम् इति विशेषणद्वयम्। मायया कल्पितः मायाकल्पितः अयं प्रपञ्चः मिथ्याभूतः अनादिमायोपादानकः इति अद्वैतिनां सिद्धान्तः। एवञ्च मायया अनादिभूतया मायया आरोपितः ब्रह्मणि अथवा स्वात्मनि आरोपितः अयं प्रपञ्चः, तस्मात् मायाकल्पितः इति विशेषणं संगच्छते। मातृतामुखः तस्य कोऽर्थः? मातृता इत्युक्ते प्रमातृत्वम् इत्यर्थः। प्रमातृत्वं, प्रमेयत्वं, प्रमाणत्वं, प्रमाणप्रमेयव्यवहारः, प्रमातृप्रमाणप्रमेय प्रमित्यात्मकः अयं लोकव्यवहारः। लोकव्यवहारे एतत् चतुष्टयमेव अस्ति, एतत् चतुष्टयस्य तिरोधाने व्यवहारे एव नास्ति। एवञ्च एतत् चतुष्टयमध्ये प्रमातृत्वं प्रथमतः आत्मनि आरोप्य अहं प्रमाता इति यः मन्यते तस्यैव अग्रे सर्वोऽपि व्यवहारः। एवञ्च प्रमातृत्वाध्यासः प्रथमः, तस्मात् मातृतामुखः इत्युक्तम्। प्रमातृत्वं नाम किं? प्रमाणजन्यज्ञानवत्वं प्रमातृत्वम्। अहं प्रमाणद्वारा किमपि जानामि, तदुपरि तदिच्छति अथवा द्वेष्मि, इच्छामि द्वेष्मि, तदनुसारेण मम प्रवृत्तिर्भवति अथवा निवृत्तिर्भवति, यत्किञ्चित् भवति। तथा च सर्वोऽप्ययं प्रापञ्चिको व्यवहारः मातृतामुखः, मातृतामुखे वर्तते। मुखे नाम प्रथमतो वर्तते इत्यर्थः। मातृता मुखे अस्ति, आरम्भे अस्ति अन्यस्य सर्वस्यापि। तस्मात् मातृतामुखः कः? द्वैतप्रपञ्चः। द्वेधा अस्माकं पुरतः उपस्थितः अयं प्रपञ्चः। द्वेधा इत्युक्ते अनेकथा इत्यर्थः। अनेकैः प्रकारैः विशिष्टः प्रपञ्चः यः पुरतः भासमानः दृश्यप्रपञ्चो वर्तते, तस्य दृश्यप्रपञ्चस्य अयं जीवः आश्रयः अस्ति। आश्रयो नाम जीवस्यैव खलु संसारित्वं। स्वकीयं संसारं स्वस्मिन् स्वात्मनि भासमानं संसारं निवर्तयितुमेव जीवः तत्त्वज्ञानम् अपेक्षते। एवञ्च सः प्रपञ्चस्य आश्रयः इत्युक्ते कोऽर्थः? तस्मिन्नेव अयं सर्वोऽपि प्रपञ्चः भासते इति कृत्वा सः प्रपञ्चाश्रयः इत्युक्तम्। एवञ्च मायाकल्पितं मातृतामुख मृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकः। वस्तुतः जीवस्य स्वरूपं किम् इति पृष्टे
जीवः सर्वदा तस्य स्वरूपमेव इत्थम् इति न मन्तव्यम्। अयं सर्वदा सर्वथा मायाकल्पितमात्रतामुख मृषाद्वैतप्रपञ्चाश्रयो न। मृषा शब्दः मध्ये वर्तते, तस्य अर्थः मया नोक्तः। मृषा नाम मिथ्या इत्यर्थः। मृषाद्वैतप्रपञ्चः, मृषाभूतः द्वैतप्रपञ्चः, मिथ्याभूतः द्वैतप्रपञ्चः इत्यर्थः। एवञ्च मायाकल्पितः यः मातृतामुखः मृषाभूतः अयं द्वैतप्रपञ्चः अस्ति खलु, तस्य आश्रयत्वेन अयं सर्वमेतत् श्रुतिवाक्याद् अवगम्यते। तस्मादेव उक्तं श्रुतिशिखोत्थाखण्डधीगोचरः इति। श्रुतिशिखा इत्युक्ते श्रुतेः शिखा इव शिखा। श्रुतिर्नाम वेदः। श्रुतीनां शिखा इव शिखा। शिखा नाम उच्चैः उपरि यत् सर्वोत्कृष्टं स्थानं यद् अलङ्करोति तत् शिखा इव शिखा इत्युच्यते। शिखा उपरि वर्तते। तद्वत् वेदस्य सर्वेषां वेदवाक्यानाम् उपरि विद्यमानं वेदवाक्यम् इत्युक्ते महावाक्यम् इत्यर्थः। तत्त्वमसि अहं ब्रह्मास्मि इत्यादि महावाक्यं श्रुतिशिखा इति शब्देन उच्यते। तादृश श्रुतिशिखातः उत्थिता या अखण्डधीः ब्रह्म अखण्डधीः, अखण्डत्वं नाम निर्विकल्प महोदय न श्रूयते। अत्र स्थगनं भवति मध्ये मध्ये। उत्पद्यमाना जन्या श्रुतिशिखोत्था तस्माद् उत्थिता या अखण्डधीः निर्विकल्पकं ब्रह्म साक्षात्कार ज्ञानं। ब्रह्म साक्षात्कारः निर्विकल्पको यः ब्रह्म साक्षात्कारः, तादृश साक्षात्कारस्य विषयः कः? जीवः, आत्मा इत्यर्थः। आत्मा यदा श्रुतिशिखोत्थाखण्डधी गोचरो भवति तदा किं भवति? मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्नोति। मिथ्याबन्धविधूननेन विकल्पोज्झितः इत्यत्र अन्वयः। परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते। कदा? यदा श्रुतिशिखोत्थाखण्डधी गोचरो भवति तदा। तदा किं भवति? मिथ्याबन्धस्य विधूननं भवति। विधूननं नाशः। मिथ्याबन्धविधूननेन विकल्पोज्झितः सन् विकल्पात् उज्झितः, विकल्पान् परित्यज्य विद्यमानः इति सामान्यतः अर्थः। एतस्य सर्वस्यापि पदस्य परिष्कृतः अर्थः वस्तुगत्या वर्णनीयः, ब्रह्मानन्दीयादिरीत्या वर्णितश्च वर्तते। सर्वम् अत्र निरूपयितुम् अवकाशो नास्ति इति चिन्तयामि। वस्तुगत्या किं वक्तव्यं? मिथ्याबन्धविधूननेन विकल्पोज्झितः इत्यत्र कथं वाक्यार्थो वक्तव्यः इति महान् विचारः ब्रह्मानन्दीये कृतः अस्ति। मिथ्याबन्धविधूननम् इत्यनेन किं विवक्षितं? विधूननं नाम नाशः इति यदा उच्यते तदा मिथ्याबन्धनाशेन इति भवति। तत्त्वज्ञानेन मिथ्याबन्धस्य नाशो भवति इत्यर्थो वर्ण्यते इत्युक्तं स्यात्। मिथ्याबन्धस्य नाशो भवति, अनन्तरं मिथ्याबन्धविधूननेन विकल्पोज्झितो भवति, नष्टविकल्पो भवति। तत्र कः अर्थः? पुनः मिथ्याबन्धस्य नाशेन
अस्य सर्वे विकल्पाः नष्टाः भवन्ति इत्युक्ते कः अर्थो वक्तव्यः इति विचारः कृतः। तत्र दृश्यप्रपञ्चं यदा स्वीकुर्मः तत्र अनादिदृश्यं किञ्चिदस्ति, सादिदृश्यमपि किञ्चिदस्ति। सर्वस्यापि अस्य तिरोधानम् अपेक्षते मोक्षाय। अनादिदृश्यं नाम किम्? अविद्या इत्यादिकं। षडस्माकमनादयः इत्यस्ति, तत्र षण्णामपि निवृत्तिर्न अपेक्षते, शुद्धचैतन्यम् एकं न निवर्तते। एवमस्ति खलु, जीव ईशो विशुद्धाचित् तथा जीवेशयोर्भिदा अविद्या तच्चितोर्योगः षडस्माकमनादयः इत्यत्र अविद्यायाः नाशः अन्ततो गत्वा अपेक्षते। अविद्या च अनादिभूतं दृश्यम्, अनादिभूतं दृश्यम्, अन्यत् सर्वम् अविद्याजन्यं दृश्यं वर्तते। अविद्या चैतन्यसम्बन्धोऽपि अनादिभूतं दृश्यम्। एवञ्च एतद्द्वयम् आदाय तत्र अर्थो वर्णितः। तत्र विकल्पशब्देन जन्य अजन्य साधारणं दृश्यम् उच्यते। तत्र मिथ्याबन्धशब्देन मिथ्याबन्धविधूननेन विकल्पोज्झितः इत्यत्र अविद्या कार्याभाव व्यापकीभूत अविद्या तत्प्रयुक्त दृश्यमात्राभाववान् इति ब्रह्मानन्दीये उक्तः अर्थः। इत्युक्ते अविद्या तत्कार्यं तस्य अभावः एकः पदार्थः, अनन्तरम् अविद्या तत्प्रयुक्तं दृश्यं सः अपरः पदार्थः। अविद्या तत्कार्योः नाशः भवति इति अभिप्रायो न। यदि ब्रह्मज्ञानेन एतस्य सर्वस्यापि नाशो भवति, ध्वंसो भवति इत्युच्यते, तर्हि ध्वंसो नाम नैयायिकरीत्या यदा परिभाषा क्रियते, ध्वंसो नाम किं भवति? कश्चन जायमानः पदार्थः, यद्यपि सः अभावपदार्थः परन्तु जायमानपदार्थः। एवञ्च जायमानस्य तस्य ध्वंसस्यापि पुनः ध्वंसः अस्ति न वा इति शङ्का भवति। यदि ध्वंसस्य ध्वंसो नास्ति तर्हि सः तत्र तिष्ठति। एवं रीत्या विद्वान् नामरूपाद् विमुक्तः इति श्रुतेः अर्थः न सङ्गच्छते। मोक्षे शुद्धचैतन्यं विहाय अन्यत् किमपि नावशिष्यते इति वक्तव्यम्। भवता यदि तत्त्वज्ञानेन मिथ्याबन्धो विनश्यति इत्यर्थः स्वीक्रियते, तर्हि मिथ्याबन्धस्य विनाशो नाम मिथ्याबन्धप्रतियोगिकध्वंसः इत्यर्थः क्रियेत उच्येत। तर्हि अयं ध्वंसोऽपि कश्चन कार्यपदार्थः, ध्वंसस्य पुनः ध्वंसो नास्ति इति प्रसिद्धिः। यद्य अस्ति इत्युच्यते तदानीमपि कोऽपि विशेषो नास्ति, यतः ध्वंसस्य ध्वंसः इति पुनः ध्वंसान्तरं तत् तत्रैव तिष्ठति न वा इति शङ्का भवति। यदि तदनुवर्तते तर्हि तत्र मोक्षे चिन्मात्रम् अवशिष्यते इति सिद्धान्तः नष्टः स्यात्। तस्मात् किं कृतम्? एतत् सर्वं मास्तु। मिथ्याबन्धविधूननं नाम ध्वंसः इत्यर्थो मास्तु, किन्तु अभावः इत्येव। अयम् अभावः वर्तते, सः अभावः तत्त्वज्ञानेन ज्ञाप्यते। अस्य अविद्यादिपदार्थजातस्य सर्वस्यापि परमार्थतः अत्यन्ताभावः सर्वदा अस्त्येव, यतोहि सः परमार्थो नास्ति इति सिद्धान्तः। कल्पितत्वादेव कल्पितस्य तस्य सर्वस्यापि अत्यन्ताभावः सर्वदा अस्त्येव, परन्तु तत्त्वज्ञानेन तस्य अत्यन्ताभावः तस्य अत्यन्ताभावस्तु जन्यो नास्ति, अत्यन्ताभावः उत्पद्यते इति न, किन्तु तत्त्वज्ञाने जाते अस्य अत्यन्ताभावो भवति इति इदानीं ज्ञाप्यते। ज्ञाप्यज्ञापकभावः इत्युक्ते व्याप्यव्यापकभावः स्वीकर्तव्यः इत्यभिप्रायेण ब्रह्मानन्दस्वामिभिः अत्र कश्चन अर्थविशेषः उच्यते। तदिदानीं विशिष्य न प्रस्तूयते मया। अर्थविशेषः उक्तः अस्ति इति सर्वैः ज्ञातव्यं तावदेव, तत्रैव पठनीयम्। एवञ्च सामान्यतः अर्थं गृह्णीमः, तत्र चिन्ता नास्ति। मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते इति उक्तम्। परमानन्दैकतानात्मकं, परमानन्दमात्रं मात्रतया अनुवर्तमानः इत्यर्थः। परमानन्दैकतानात्मकः मोक्षः, मोक्षस्य विशेषणं परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः इति एतावता श्लोकस्य अर्थः सामान्यतः उक्तः। अग्रे श्रीराम विश्वेश्वर माधवानाम् ऐक्येन साक्षात्कृतमाधवानां स्पर्शेन निर्धूततमोरजोभ्यः पादोत्थितेभ्योस्तु नमो रजोभ्यः इति गुरुवन्दनात्मकः श्लोकः। रजोभ्यः नमः अस्तु
रजः रजो नाम धूलीकणानि कणाः इत्यर्थः धूलयः पादधूलयः पादे पादे संलग्नाः धूलयः धूलीकणाः भवन्ति ते तत्र रजशब्देन गृह्यन्ते तेषां रजसां कृते मम नमस्कारः अस्तु गुरूणां पादाद् उत्थितेभ्यः रजोभ्यः पादोत्थितेभ्यः पादाद् उत्थितेभ्यः रजोभ्यः नमः अस्तु इति केषां पादाद् उत्थितेभ्यः रजोभ्यः इत्युक्ते श्रीराम विश्वेश्वर माधवानाम् इति त्रयः गुरवः एतेषां त्रयः गुरवः इत्युक्ते साक्षात् गुरवः इति न साक्षात् विद्याम् उपदिष्टवन्तः इत्युक्ते माधवसरस्वतयः ते एव साक्षात् गुरवः अन्ये तु श्रीराम तत्र सन्यासी नाम किमिति न ज्ञायते श्रीराम सरस्वती इति किमपि स्यात् श्रीराम विश्वेश्वर माधवाः त्रयः त्रयः आचार्याः भवन्ति एके तु परमगुरवः अनन्तरं गुरवः गुरवः विश्वेश्वर सरस्वतयः इति वक्तव्यं ते मठाधिपतयः तस्मात् तेपि गुरुत्वेन गण्यन्ते अनन्तरं माधव सरस्वतयः ते तु साक्षात् ग्रन्थं पाठितवन्तः इति विद्यागुरवः इत्येवं त्रयः आचार्याः प्रणम्यन्ते श्रीराम विश्वेश्वर माधवानां तेषां पादाद् उत्थितेभ्यः रजोभ्यः नमः अस्तु इत्यन्वयः स्पष्टः एते च आचार्याः कीदृशाः इत्युक्ते साक्षात्कृतमाधवानाम् एते साक्षात्कृतमाधवाः माधवो नाम परमात्मा साक्षात्कृतः माधवः यैः ते साक्षात्कृतमाधवाः परमात्मा साक्षात्कारं लब्धवन्तः इत्यर्थः अतः साक्षात्कृतमाधवानां श्रीराम विश्वेश्वर माधवानाम् इत्युक्तम् कथं साक्षात्कृतवन्तः परमात्मा अन्यः अहमन्यः इति साक्षात्कृतं वा न ऐक्येन साक्षात्कृतमाधवानाम् ऐक्येन साक्षात्कारं प्राप्तवन्तः इत्युक्ते तत्त्वं तु एकमेव इति अद्वैत सिद्धान्तः यादृशो वर्तते तादृशं सिद्धान्तं मनसि निधाय साधनां कृत्वा परमात्मा साक्षात्कारं प्राप्तवन्तः इत्यभिप्रायः श्रीराम विश्वेश्वर माधवानाम् ऐक्येन साक्षात्कृतमाधवानां स्पर्शेन निर्धूततमोरजोभ्यः पादोत्थितेभ्योऽस्तु नमोरजोभ्यः तेषां पादाद् उत्थितेभ्यः रजोभ्यः नमः अस्तु तानि रजांसि कीदृशानि इति वक्तव्यं किल तदुच्यते स्पर्शेन निर्धूततमोरजोभ्यः येषां रजसां स्पर्शनमात्रेण अस्माकं रजस्तमो गुणाः निर्धूताः भवन्ति निर्धूताः शोधिताः निर्मार्जिताः भवन्ति इत्यर्थः किं रजोगुणः तमोगुणश्च रजस्तमोभ्यः निर्धूततमोरजोभ्यः स्पर्शेन निर्धूततमोरजोभ्यः रजोभ्यः पादोत्थितेभ्यः रजोभ्यः नमः अस्तु इति द्वितीयश्लोकः अनन्तरं बहुभिर्विहिताः बुधैः परार्थं विजयन्ते मितविस्तृताः निबन्धाः मम तु श्रम एष नूनम् आत्मं भरितां भावयितुं भविष्यतीह बहुभिर्विहिताः बुधैः बुधाः नाम पंडिताः इत्यर्थः प्राचीनैः अनेकैः पंडितैः अद्वैताचार्यैः परार्थं परेषां कृते परान् व्युत्पादयितुं शिष्याणां कृते बहुभिः आचार्यैः अनेके ग्रन्थाः अद्वैतग्रन्थाः इतः पूर्वमेव विरचिताः एव वर्तन्ते बहुभिर्विहिताः बुधैः परार्थं विजयन्ते अमितविस्तृताः निबन्धाः अतिविस्तृताः अनेके वेदान्तनिबन्धाः भामती विवरणादयः अनेके तत्त्वप्रदीपिकादयः अनेके ग्रन्थाः अतिविस्तृताः ग्रन्थाः विराजन्ते तर्हि अयं नूतनः ग्रन्थः किमर्थं प्रणीयते मया व्यर्थ एव खलु इत्युक्ते सत्यं परेषां कृते नोपयुज्येत मम कृते एव मया कृतम् इति उच्यते मम तु श्रम एष नूनम् आत्मं भरितां भावयितुं भविष्यति इह
परेषां कृते नापेक्षते वा मास्तु प्राचीनैः कृता एव ग्रन्थाः अनेके वर्तन्ते परन्तु एतद् ग्रन्थरचनेन मम तु अद्वैते काचन निष्ठा सम्पन्ना एव इति आचार्यः स्वयं वदति मम तु श्रम एष अयं श्रमः नूनम् आत्मं भरितां भावयितुं ममैव श्रेयसे अवश्यं भविष्यत्येव तस्मात् परेषाम् उपयोगः अस्ति न वा यदि नास्ति चेदपि मम तु अयं श्रमः व्यर्थः इति अहं नैव चिन्तयामि इति प्रथमतः उक्त्वा अनन्तरं वदति श्रद्धाधनेन मुनिना मधुसूदनेन संगृह्य शास्त्रनिचयं रचितातियत्नात् बोधाय वादिविजयाय च सत्वराणाम् अद्वैतसिद्धिरियमस्तु मुदे बुधानाम्। वस्तुगत्या परेषामपि अस्य ग्रन्थस्य महत् प्रयोजनं भवत्येव इति वदति। कथं भवति इत्युक्ते श्रद्धाधनेन मुनिना मधुसूदनेन मया मधुसूदन सरस्वती श्रीचरणाः ग्रन्थस्य प्रणेतारः मया मधुसूदनेन मुनिना श्रद्धाधनेन इत्युक्ते श्रद्धाधनेन इति विशेषणं किं सूचयति अत्यन्तं श्रद्धया संगृह्य शास्त्रनिचयम् अतियत्नात् शास्त्रनिचयं संगृह्य इतः पूर्वं विद्यमानान् सर्वान् वेदान्तग्रन्थान् संगृह्य इदं नूतनतया विरचितमस्ति। तस्मात् बहूनां ग्रन्थानां दर्शनाय येषाम् अवकाशो न भवति तैरपि अद्वैतसिद्धान्तः दृढतया अवगन्तव्यश्चेत् अयं ग्रन्थः उपयुज्यते इति प्रदर्शयति। संगृह्य शास्त्रनिचयं रचिता अतियत्नात् रचिता इति कुत्र अन्वयः अद्वैतसिद्धिः रचिता अद्वैतसिद्धिः इयं रचिता। किमर्थं बोधाय वादिविजयाय च सत्वराणां सत्वराः इत्युक्ते कोऽर्थः त्वरया अन्विताः वेगेन इदं ज्ञातव्यमस्ति। बहूनां ग्रन्थानां परीक्षार्थम् इदानीम् अवकाशो नास्ति। वेगेन प्रश्नोत्तरक्रमेण अद्वैतिना वक्तव्यानां प्रश्नानाम् उत्तराणि ज्ञातव्यानि इति ये इच्छन्ति बोधाय वादिविजयाय च प्रथमतः बोधः अपेक्षते स्वयं बोद्धव्यं प्रश्नानाम् उत्तरं कथं वक्तव्यम् अद्वैतसिद्धान्तः कथं प्रतिष्ठापनीयः इत्यस्मिन् विषये बोधः अपेक्षते स्वयम्। अनन्तरं वादिविजयाय च उपयुज्यते। ये वादिनः विवादं कुर्वन्ति तेषां प्रश्नानाम् उत्तरं वक्तव्यं चेत् अस्य प्रश्नस्य उत्तरं कुत्र भवति इति प्राचीनग्रन्थान् सर्वान् अन्विष्य यदि उत्तरं प्राप्तव्यं तर्हि श्रमो भवति। तं श्रमं वारयितुं मया अयम् उद्यमः कृतो वर्तते। एवञ्च बोधाय वादिविजयाय च सत्वराणां त्वरया वेगेन तत्त्वं ज्ञातुम् ये इच्छन्ति तेषां कृते इयम् अद्वैतसिद्धिः अस्तु बुधानां मुदे अस्तु पंडितानां मोदाय कल्पताम् इति वदति। तत्र बोधाय इत्यनेन अस्मिन् ग्रन्थे वादकथा अप्यस्ति वादिविजयाय च इत्यनेन जल्पकथा अप्यस्ति इति उभयम् अत्र सूच्यते। अयं ग्रन्थः गुरुशिष्य संवाद कथायामपि तत्त्वबुभुत्सु कथा वादः तत्त्वं बोद्धुं यः शिष्यः गुरोः सकाशे अध्येतुम् इच्छति तस्यापि अयं ग्रन्थः उपयोगाय कल्पते। यस्तु शास्त्राध्ययन अनन्तरं वादिनां प्रश्नानाम् उत्तरं वक्तुं सामर्थ्यं प्राप्तुम् इच्छति तस्यापि अयं ग्रन्थः उपयुज्यते। एवञ्च जल्पकथायाः अपि स्वरूपम् अस्मिन् ग्रन्थे अस्ति वादकथायाः अपि स्वरूपम् अस्मिन् ग्रन्थे अस्ति। तत्र सम्पूर्णः ग्रन्थः कीदृशः इत्युक्ते जल्पकथा वा अत्र वादकथा वा इति तु न वक्तव्यम्। तत्र उभयथा अपि भवति। कुत्रचित् शिष्यं प्रति उच्यते कश्चन अंशः तत्त्वजिज्ञासुं शिष्यं प्रति उच्यते कश्चन अंशः ये प्रतिवादिनः भवन्ति तान् प्रति उच्यते। एतत् सर्वं सन्दर्भेण तत्र तत्र द्रष्टुं शक्यते इति आशयः। बोधाय वादिविजयाय च सत्वराणाम् अद्वैतसिद्धिरियमस्तु मुदे बुधानाम्। एतावता मङ्गलश्लोकाः समाप्ताः। इदानीं ग्रन्थः आरभ्यते। तत्र
अद्वैतसिद्धेर्द्वैतमिथ्यात्वसिद्धिपूर्वकत्वात् द्वैतमिथ्यात्वमेव प्रथमम् उपपादनीयम् इत्याद्या पंक्तिः। अद्वैतसिद्धेः द्वैतमिथ्यात्वसिद्धिपूर्वकत्वात् द्वैतमिथ्यात्वमेव प्रथमम् उपपादनीयम्। ह्यः उपक्रमभाषणे गुरुचरणैः उक्तम् अस्मिन् ग्रन्थे 4 परिच्छेदाः वर्तन्ते। तत्र पूर्णः प्रथमपरिच्छेदः मिथ्यात्वनिरूपणायैव प्रवृत्तः इति। पूर्णः ग्रन्थस्य अर्धभागः मिथ्यात्वनिरूपणायैव प्रवृत्तः। अनन्तरम् अद्वैतसिद्धिर्निरूप्यते। द्वितीयपरिच्छेदे अद्वैतसिद्धिर्निरूप्यते। किमर्थं तथा इति कारणं वदति अद्वैतसिद्धेर्द्वैतमिथ्यात्वसिद्धिपूर्वकत्वात्। द्वैतं नाम दृश्यप्रपञ्चः। दृश्यप्रपञ्चस्य मिथ्यात्वं साधयित्वा एव अद्वैतं साधयितुं शक्यते इति यथाश्रुतः वाक्यार्थः। अद्वैतसिद्धेः द्वैतमिथ्यात्वसिद्धिपूर्वकत्वं। पूर्वकत्वं नाम किम्? इदं पूर्वं भवति इत्यर्थः। अद्वैतसिद्धिः पश्चात् भवति, द्वैतमिथ्यात्वसिद्धिः ततः पूर्वं भवति इत्यर्थः। तस्मात् अद्वैतसिद्धेर्द्वैतमिथ्यात्वसिद्धिपूर्वकत्वात् यत् पूर्वं भवति तदेव खलु प्रथमतः वक्तव्यं। तस्मात् द्वैतमिथ्यात्वं उपपाद्य तस्य निरूपणं कृत्वा अनन्तरमेव अद्वैतसिद्धिः निरूपयितुं शक्यते इति अर्थः लभ्यते। परन्तु अत्र एतावता अर्थवर्णनेन न पर्याप्तं न भवति। एतावता अर्थवर्णनम् अत्र पर्याप्तं न भवति। इतोपि विशिष्य अर्थः वक्तव्यः। यतोहि तार्किकपद्धत्या अयं ग्रन्थः रचितः। तस्मात् तार्किकाणां तत्र यथा सम्मतिर्भवति तथा अर्थः अपेक्षते। तत्र अन्तःप्रविश्य निरूपणम् अपेक्षते। अन्तःप्रविश्य निरूपणं नाम अद्वैतसिद्धिः द्वैतमिथ्यात्वसिद्धिपूर्विका इत्यस्य कोऽर्थः इति प्रश्नस्य उत्तरं वक्तव्यम्। अद्वैतसिद्धिः द्वैतमिथ्यात्वसिद्धिपूर्विका इत्यस्य कोऽर्थः? कोऽर्थः इत्युक्ते किं? द्वैतमिथ्यात्वसिद्धिः प्रथमं भवति, अनन्तरम् अद्वैतसिद्धिर्भवति इत्यर्थः। एवमेव भवति इति वा? एवमेव भवति इत्यर्थः। कुतः एवं? द्वैतमिथ्यात्वसिद्धिं विना अद्वैतसिद्धिर्न भवति इति कथनस्य कः आशयः? किम् अद्वैतसिद्धिं प्रति द्वैतमिथ्यात्वसिद्धिः कारणम् इत्यर्थो वा? कारणं चेत् कथम् अनयोः कार्यकारणभावः? एतत् सर्वं वक्तव्यम्। अन्यथा केवलम् उक्त्वा अद्वैतसिद्धिः द्वैतमिथ्यात्वसिद्धिं विना अद्वैतसिद्धिर्न भवति इति कथनेन लाभो नास्ति। तस्मात् अभिप्रायविशेषो वक्तव्यः। तत्र यत्नः क्रियते ब्रह्मानन्दस्वामिभिः यथा अस्य अभिप्रायविशेषः वर्णितः तथा वक्तव्यम्। अद्वैतसिद्धिः इति शब्दस्य कोऽर्थः? इदानीम् अद्वैतसिद्धिः इति कश्चन ग्रन्थः अस्माभिः पठ्यते। अयं ग्रन्थः इति अर्थो न। अद्वैतसिद्धिः इति ग्रन्थः अस्ति। ग्रन्थे अद्वैतसिद्धिः इति शब्दः प्रयुज्यते। अयं ग्रन्थः द्वैतमिथ्यात्वसिद्धिपूर्वकः इति तु अर्थो न। तथा नास्ति। किं तर्हि अद्वैतसिद्धिः इति शब्दस्य कोऽर्थः इत्युक्ते तत्र उक्तं द्वैताभावोपलक्षित ब्रह्म निर्विकल्पक निश्चयः अद्वैतसिद्धिः इति। इदं सर्वैः विलिख्य स्थापनीयं। द्वैताभाव उपलक्षित ब्रह्म निर्विकल्पक निश्चयः, ब्रह्म विषयकः निर्विकल्पक निश्चयः। अद्वितीयं ब्रह्म, अद्वितीयं ब्रह्म इत्याकारक निश्चयः इति न वक्तव्यं। यतः निर्विकल्पक निश्चयः, निर्विकल्पक ज्ञानस्य आकारः न वक्तव्यः। अतः ब्रह्म निर्विकल्पक निश्चयः इत्येव वक्तव्यं। निर्विकल्पक ज्ञानस्य आकारः अस्माभिः न वक्तव्यः। निर्विकल्पक ज्ञानम् अद्वैतसिद्धिर्नाम निर्विकल्पकम् एकं ज्ञानं। द्वैताभाव उपलक्षित ब्रह्म विषयक निर्विकल्पक ज्ञानं। ज्ञानं नाम निश्चयात्मकं ज्ञानं, परमात्मकं ज्ञानं, अप्रामाण्य शंका अनास्कन्दितं ज्ञानम्। एवं रीत्या वक्तव्यं तार्किकपरिभाषया उच्यते चेत्। एवञ्च
अद्वैतसिद्धिर्नाम का इत्युक्तं द्वैताभाव उपलक्षित, तत्र उपलक्षित इति कश्चन शब्दः। सः किमर्थम् उच्यते इत्युक्ते उपलक्षितम्, उपलक्षितम् इति शब्दः विशिष्टम् इति शब्दः, एतत् शब्दद्वयं ज्ञातव्यम्। तस्य सामान्यतः अर्थः कथं वक्तव्यः, विशिष्टम् इत्युक्ते तेन सहैव सर्वदा विद्यमानं विशिष्टं, तादृशो धर्मः विशेषणम् इत्युच्यते। सहैव सर्वदा न भवति, केवलं सूचयितुम् आगतः, तादृशो धर्मः उपलक्षणम् इति उच्यते। तस्य परिष्कृतं स्वरूपम् इदानीं मास्तु, वक्तव्यं चेत् परिभाषादिषु उक्तं कार्यान्वयित्वं विशेषणत्वं, कार्य अनन्वयित्वे सति व्यावर्तकत्वम्, अविद्यमानं सत् व्यावर्तकत्वम्, उपलक्षणत्वम् इत्येतत् सर्वम् उक्तमेव। एवञ्च पश्यन्तु, द्वैताभाव उपलक्षित ब्रह्म विषयक निर्विकल्पक निश्चयः इत्युक्तम्। निर्विकल्पक निश्चयस्य विशेषणं द्वैताभाव उपलक्षितत्वं, द्वैताभाव उपलक्षित अथवा द्वैताभाव उपलक्षितं यत् ब्रह्म, तथा भवतु, द्वैताभावोपलक्षितं यत् ब्रह्म तद्विषयकः निर्विकल्पक निश्चयः। तत्र द्वैताभावः विशेषणम् इति किमर्थं नोच्यते इत्युक्ते, विशेषणम् इति यदि उच्यते तर्हि द्वैताभावोऽपि तत्र भासते इति स्यात्, ज्ञायते खलु। नीलविशिष्टघटज्ञानम् इत्युक्ते नैल्यमपि तत्र विशेषणं, तर्हि तत्र विशेषणं तत्र ज्ञाने विषयो भवति। यदि ज्ञाने विषयो भवति तर्हि निर्विकल्पकनिश्चये एव न भवति सः। तस्मात् द्वैताभावस्तु उपलक्षणविधया प्रवेश्यते इति उच्यते। एवञ्च द्वैताभाव उपलक्षितं यत् ब्रह्म, तादृश ब्रह्म विषयकः निर्विकल्पक निश्चयः अद्वैत सिद्धिः इति शब्देन उच्यते। एतादृशी अद्वैत सिद्धिरेव अविद्या निवर्तिका। अन्ततो गत्वा अद्वैत सिद्धिर्नाम किं, ब्रह्मज्ञानम् इत्यर्थः। अविद्या निवर्तकं ब्रह्मज्ञानमेव अद्वैत सिद्धि शब्देन उच्यते। सा अद्वैत सिद्धिः कदा भवति, द्वैत मिथ्यात्व निश्चयं विना न भवति इति। द्वैतं मिथ्या, ब्रह्मातिरिक्तं यत् द्वैतं वर्तते, द्वैत प्रपञ्चः मिथ्या इत्याकारक निश्चयं विना अद्वैत सिद्धिर्न भवति इति वाक्यस्य अर्थः लभ्यते। इतः परं पुनः विचारणीयं। द्वैताभाव उपलक्षित, द्वैताभावः उपलक्षणं, द्वैतं नाम द्वैत प्रपञ्चः, द्वैत प्रपञ्चस्य अभावः उपलक्षणं, द्वैताभावेन उपलक्षितं यत् ब्रह्म, तादृश ब्रह्म विषयकः यः निर्विकल्पक निश्चयः, तादृशं निर्विकल्पक निश्चयं प्रति द्वैत मिथ्यात्वज्ञानं कारणम् इति वक्तुं न शक्यते। कुतः, कार्यकारणभावः कथम् उच्यते भवता? एकं ज्ञानम् अन्यस्य ज्ञानस्य कारणमिति खलु आयाति। उक्तः यः अद्वैत सिद्धि पदार्थः, तं प्रति द्वैत मिथ्यात्व निश्चयः कारणम् इत्युक्ते द्वैत मिथ्यात्व निश्चयोपि अपरं ज्ञानम्, एकं ज्ञानम् अन्यस्य ज्ञानस्य कारणं, यथा व्याप्ति ज्ञानम् अनुमितिं प्रति कारणम् इतिवत्। तद्वद् भवता उक्तं वर्तते। तर्हि कार्यकारणभावः कीदृशः, कया विधया उच्यते, सर्वम् एतद् वक्तव्यम्, अन्यथा तस्य प्रयोजनं नास्ति। तर्हि सामान्यतः इत्थं वक्तुं शक्यते वा इति यत्नः कर्तव्यः। यथाश्रुतार्थं स्वीकुर्मः। द्वैताभावोपलक्षित निर्विकल्पक निश्चयः खलु अद्वैत सिद्धिः। तत्र अद्वैत सिद्धिं प्रति द्वैत सत्यत्व निश्चयः प्रतिबन्धकः। यदा द्वैत प्रपञ्चः सत्यः इति यः निश्चयः अस्ति, अयं निश्चयः यावत्पर्यन्तम् अस्ति तावत्पर्यन्तम् अद्वैत सिद्धिः न भवति इति कृत्वा अद्वैत सिद्धिं प्रति द्वैत सत्यत्व निश्चयः प्रतिबन्धको वर्तते। तथा च प्रतिबन्धकस्य अपनयं विना कार्यं न जायते। यद्यपि अद्वैत सिद्धिः वाक्यात् तत्त्वमसि इत्यादि वाक्यात् भवति, वाक्यादेव वाक्यार्थबोधः जायते। अद्वैत सिद्धिः कस्मात् भवति, वाक्यात् भवति, ज्ञातव्यं। द्वैताभावोपलक्षित निर्विकल्पक ब्रह्म निश्चयः कस्मात् भवति, एकमेवाद्वितीयम् इत्यादि वाक्यात् भवति इति वक्तव्यं। परन्तु वाक्यादपि सः शाब्दबोधः, निर्विकल्पकः शाब्दबोधः नैव स्यात्। कदा स्यात्, द्वैत प्रपञ्चस्य सत्यत्वबुद्धिः यदा अनुवर्तते। तस्मात् द्वैत सत्यत्वबुद्धिः अद्वैत सिद्धिं प्रति
प्रतिबन्धिका भवति तस्मात् प्रतिबन्धकविघटनाय द्वैतमिथ्यात्वनिश्चयः प्रथमतः अपेक्षते इति वक्तुं शक्यते खलु इति चेत् न एवं वक्तुं न शक्यते किमर्थं निर्विकल्पकनिश्चयः खलु अद्वैतसिद्धिः इति भवता उक्तं निर्विकल्पकनिश्चयस्य प्रतिबध्यत्वमेव नास्ति निर्विकल्पकनिश्चयः निर्विकल्पकं ज्ञानं नैव प्रतिबध्यं न वा प्रतिबन्धकम् इति वर्तते प्रतिबन्धकत्वम् अस्ति न वा इति अस्माभिः अस्माकं शास्त्रे किञ्चित् भिन्नं वक्तव्यं तदनन्तरं पश्यामः प्रतिबध्यत्वं नास्ति इति इदानीं ज्ञातव्यं तदेव नैयायिकाः पृच्छेयुः यदि निर्विकल्पकनिश्चयः अद्वैतसिद्धिः इति उच्यते तत् अन्येन केनचित् ज्ञानेन प्रतिबध्यते इति कथं वक्तुं शक्यते नैव शक्यते इति सः नाङ्गीकरोति तस्मात् निर्विकल्पकनिश्चयः अद्वैतसिद्धिशब्दस्य अर्थः इत्युक्तं चेत् तस्य प्रतिबध्यत्वमेव नास्ति इति कृत्वा द्वैतसत्यत्वनिश्चयः तस्य प्रतिबन्धको भवति तस्मात् प्रतिबन्धकविघटनाय द्वैतमिथ्यात्वनिश्चयः आवश्यकः इति उपपादयितुं न शक्यते कथं तर्हि उपपादनीयं विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम् इति रीत्या उपपादयितुं शक्यते वा न शक्यते यतः इदं विशिष्टज्ञानमेव न द्वैताभाव उपलक्षित निर्विकल्पक ब्रह्मनिश्चयः खलु अद्वैतसिद्धिः इदं विशिष्टज्ञानमेव न तस्मात् विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणमिति रीत्या वा अभावज्ञानं प्रति प्रतियोगिज्ञानं कारणमिति रीत्या वा एवं रीत्या कार्यकारणभावः एव वक्तुं न शक्यते तस्मात् कथम् इति शङ्का तिष्ठति अद्वैतसिद्धेः द्वैतमिथ्यात्वसिद्धिपूर्वकत्वं कथम् इति तद् वक्तव्यं तत्र इत्थम् उपपादनीयम् इति ब्रह्मानन्दस्वामिनः वदन्ति अद्वैतसिद्धिर्नाम द्वैताभाव उपलक्षित ब्रह्म निर्विकल्पकनिश्चयः इति खलु उक्तं तत्र उपलक्षितबुद्धिं प्रति विशिष्टबुद्धिः कारणम् इति कार्यकारणभावः वर्तते उपलक्षितबुद्धिं प्रति विशिष्टबुद्धिः कारणम् इत्युक्ते उपलक्षितबुद्धिः तदुपलक्षितबुद्धिं प्रति तद्विशिष्टबुद्धिः कारणम् इति कश्चन कार्यकारणभावः पश्यन्तु अद्वैतसिद्धेः व्याख्याने युष्माकं तर्कशास्त्रज्ञानम् अपेक्षते इति कथनस्य इदमेव कारणम् इदानीं मया कश्चन यथाश्रुतार्थः उक्त्वा गन्तव्यश्चेत् किमपि क्लेशो नास्ति अद्वैतसिद्धिरपेक्षते तर्हि द्वैतमिथ्यात्वनिश्चयः अपेक्षते अग्रे पठामः इत्युक्ते किमपि नास्ति परन्तु एवं रीत्या यदा व्याख्यानं कर्तव्यं तदा युष्माकं तर्कशास्त्रज्ञानम् अपेक्षते एव अस्तु प्रकृते आगच्छामः उपलक्षितबुद्धिं प्रति विशिष्टबुद्धिः कारणम् इति कार्यकारणभावः वर्तते तदुपलक्षितबुद्धिं प्रति तद्विशिष्टबुद्धिः कारणम् इति तदुपलक्षितबुद्धिर्नाम का इत्युक्ते तदुपलक्षितत्वं नाम किं तत्सम्बन्धोत्तरकालीन तदभाववत्वं तदुपलक्षितत्वम् इत्यस्ति उदाहरणे योजयामि काकोपलक्षितं देवदत्तगृहम् इत्यस्ति देवदत्तस्य किं गृहम् इति पृष्टं यत्र काकः उपविशति तदेव देवदत्तस्य गृहम् इत्युच्यते इदानीं काकः इतः परम् अग्रिमक्षणे ततः डयते तथापि तत् देवदत्तगृहं तथैव तत्रैव अस्ति इदानीम् अत्र काकः उपलक्षणम् इत्युच्यते काकः यदा यतः परं ततः उत्थाय डयते तत्सम्बन्धोत्तरं काकः प्रथमं तत्र गत्वा उपविशति तदयं पश्यति काकविशिष्टत्वेन देवदत्तगृहं प्रथमक्षणे पश्यति अनन्तरं काकः ततो डयते इदानीं तत्सम्बन्धोत्तरकाले तदभावः तत्र अस्ति काकस्य सम्बन्धः प्रथमक्षणे जातः अनन्तरं सः ततः उत्थितः डयते तर्हि तत्सम्बन्धोत्तरकालं तदभावः तत्र काकाभावः देवदत्तगृहे अस्ति एवमेव इत्युक्ते किम् उक्तम् इदानीं काकवत्वेन काकविशिष्टत्वेन प्रथमतः देवदत्तगृहं यः पश्यति तस्य कृते एव सः काकः उपलक्षणं भवति अग्रिमक्षणे यदा काकः ततः उत्थितः ततः परम् उत्थितः काकः उपलक्षणम् इत्युच्यते उपलक्षणविधया देवदत्तस्य गृहम् इतरस्मात् गृहात् व्यावर्तयति इति वक्तव्यम् एवञ्च किं जातं प्रथमतः काकविशिष्टं देवदत्तगृहम् इति बुद्धिः तस्य जायते तदनन्तरं काकोपलक्षितं देवदत्तगृहम् इति बुद्धिर्जायते इति वक्तव्यम् एवञ्च काकोपलक्षितं देवदत्तगृहम् इति बुद्धिं प्रति काकविशिष्टं देवदत्तगृहम् इति बुद्धिरपेक्षते कारणम्
इति कार्यकारणभावः तार्किकाणां सम्मतः। तदस्माकम् अत्र अपेक्ष्यते। द्वैताभावोपलक्षित निर्विकल्पक ब्रह्मनिश्चयं प्रति द्वैताभावविशिष्ट ब्रह्मनिश्चयः अपेक्ष्यते इत्यायाति। द्वैताभाव उपलक्षित ब्रह्म निर्विकल्पकनिश्चयः निर्विकल्पकनिश्चयः इति कृत्वा न, उपलक्षितबुद्धिः इयं द्वैताभाव उपलक्षितबुद्धिः इति कृत्वा इमां बुद्धिं प्रति कारणीभूता बुद्धिर्भवति द्वैताभावविशिष्टब्रह्मबुद्धिः। तर्हि यथा काकविशिष्टं देवदत्तगृहम् इति बुद्धि कारणमित्युक्तं तद्वत् द्वैताभावविशिष्टं ब्रह्म इत्याकारकनिश्चयः प्रथमतः अपेक्ष्यते। द्वैताभावविशिष्टं ब्रह्म इत्यस्य कोऽर्थः? ब्रह्मणि द्वैताभावो वर्तते इत्यर्थः। तर्हि ब्रह्मणि द्वैताभावो वर्तते इति यः जानाति सः ब्रह्मवृत्ति अत्यन्ताभावस्य प्रतियोगी द्वैतम् इत्यपि जानाति। इदमेव द्वैतमिथ्यात्वनिश्चयो नाम। द्वैतस्य मिथ्यात्वनिश्चयो नाम कः? द्वैतप्रपञ्चः अत्यन्ताभावप्रतियोगी इति निश्चयः। यस्य अत्यन्ताभावः उच्यते सः अत्यन्ताभावस्य प्रतियोगी। इदानीं द्वैतप्रपञ्चस्य अत्यन्ताभावः श्रुत्या उपदिश्यते। नेह नानास्ति किञ्चन इति श्रुतिः, अथवा एकमेव अद्वितीयम् इति श्रुतिः। इमाः सर्वाः श्रुतयः द्वैतस्य द्वैतप्रपञ्चस्य अत्यन्ताभावं बोधयति। यदा श्रुतिः अत्यन्ताभावं बोधयति ततः परं वयं विचारं कुर्मः। यदि प्रपञ्च एव नास्ति इत्युच्यते तर्हि यद् दृश्यते तस्य का गतिः इति पृष्ट्वा अनन्तरं व्यावहारिकसत्ताक एव अयं प्रपञ्चः पारमार्थिकसत्ताको न इत्येवं रूपेण श्रुतेरभिप्रायं निरूपयिष्यामः। परन्तु श्रुतिस्तु किम् उपदिशति? प्रपञ्चो नास्ति इत्येव उपदिशति, नास्ति इत्येव उपदिशति। एवञ्च अत्यन्ताभावप्रतियोगी अयं प्रपञ्चः, जगत् अत्यन्ताभावप्रतियोगी इति उपदिशति। एवञ्च ब्रह्मणि प्रपञ्चो नास्ति इति खलु श्रुतिरुपदिशति। अस्य अर्थः कः? ब्रह्मणि विद्यमानस्य अत्यन्ताभावस्य प्रतियोगी प्रपञ्चः इत्यर्थः। ब्रह्मणि कस्य अत्यन्ताभावो वर्तते? प्रपञ्चस्य अत्यन्ताभावो वर्तते। तस्य अत्यन्ताभावस्य प्रतियोगी भवति प्रपञ्चः। तर्हि ब्रह्मणि विद्यमानस्य अत्यन्ताभावस्य प्रतियोगी प्रपञ्चः। ब्रह्मनिष्ठ अत्यन्ताभावप्रतियोगित्वं प्रपञ्चस्य मिथ्यात्वं नाम। एवम् इदं मिथ्यात्वं श्रुत्या अवगम्यते इत्यर्थः। कथम् अवगम्यते इत्युक्ते श्रुतिः या कापि श्रुतिः अद्वैतसिद्धिं जनयति। अवगतं खलु? अद्वैतसिद्धिं जनयति। अद्वैतसिद्धिं जनयति इत्युक्ते द्वैताभावोपलक्षित निर्विकल्पक ब्रह्मनिश्चयं जनयति। सा श्रुतिः प्रथमतः किं करोति? ब्रह्मणि द्वैताभावविशिष्टबुद्धिं जनयति। ब्रह्म द्वैताभावविशिष्टम् इति बुद्धिं जनयति। तस्यां बुद्धौ ब्रह्मवृत्तितया द्वैताभावः विषयः। तर्हि तुल्यवित्तिवेद्यत्वम् इति उच्यते। तुल्यवित्तिवेद्यत्वज्ञाने रीत्या ब्रह्मवृत्ति अत्यन्ताभावप्रतियोगित्वं प्रपञ्चे अवगाहते। तदेव प्रपञ्चस्य मिथ्यात्वम् इति कृत्वा प्रपञ्चमिथ्यात्वज्ञानं प्रपञ्चमिथ्यात्वनिश्चयः नियमेन अद्वैतसिद्धेः पूर्वम् अस्ति इत्येवं रूपेण अस्याः पङ्क्तेः अर्थो वक्तव्यः इति आशयः। तत्र ब्रह्मणि प्रसक्तस्य प्रपञ्चस्य यदा अत्यन्ताभावो बोध्यते तदा एव प्रपञ्चस्य मिथ्यात्वं सिद्ध्यति इति अस्ति। श्रुतिस्तथा करोति वा इत्युक्ते करोति। कुत्र तथा दृश्यते इत्युक्ते एकम् उदाहरणं वक्तव्यम्। सदैव सौम्येदमग्र आसीत् एकमेव अद्वितीयम् इति वाक्यं छान्दोग्ये वर्तते। सदैव सौम्य इदम् अग्र आसीत्। अग्रे सृष्टेः पूर्वम् इदं परिदृश्यमानं सकलं जगत् सदैव आसीत् इत्युक्त्वा श्रुतिः किं वदति? एकमेव अद्वितीयम् इति वदति। अत्र एकमेव अद्वितीयम् इति वाक्यं प्रपञ्चनिषेधं करोति। एकम् एव अद्वितीयं, द्वितीयसम्बन्धः एव नास्ति इति वदति। तर्हि पूर्वं किम् उक्तम्? इदं सर्वं सदैव आसीत् इत्युक्तम्। इदं सर्वम् इदानीं परिदृश्यमानं सकलं जगत् सद्रूपं ब्रह्मैव आसीत् इत्युक्त्वा तच्च सद्रूपं ब्रह्म कीदृशं?
एकमेव अद्वितीयम्। तर्हि इदम् इति यदुक्तं तस्य का गतिः? तद् मिथ्यैव इत्यर्थः। एवञ्च सृष्टेः पूर्वम् इदं सर्वं ब्रह्मैव सदैव सद्रूपं ब्रह्मैव आसीत् इति कथनेन परिदृश्यमानप्रपञ्चतादात्म्यं ब्रह्मणि उपदिष्टम्। यतः इदानीमपि तत् तादात्म्यमस्ति एव। पूर्वं नामरूपाभ्यां व्याकृतस्य प्रपञ्चस्य इदानीं दर्शनमस्ति। इतः पूर्वम् इदं सर्वं परिदृश्यमानं सद्रूपम् आसीत् इति तयोस्तादात्म्यम् उक्त्वा अनन्तरं तस्य सत्पदार्थस्य स्वभावः कीदृशः इत्युक्ते एकमेव अद्वितीयम् इति, एकम् एव अद्वितीयम् इति पदत्रयेण सजातीय विजातीय स्वगत भेदं निषेधति श्रुतिः। तस्मात् एकमेव अवशिष्यते इत्येवं सन्मात्रं तस्य सन्मात्रतां व्यवस्थापयति इत्यस्ति। अत्र इमं सन्दर्भम् इदानीं पश्यन्तु। प्रथमतः परिदृश्यमानस्य प्रपञ्चस्य तादात्म्यम् उक्तम्। तर्हि इदं ब्रह्म तादात्म्येन प्रतीयमानं यत् ब्रह्म तत् द्वैतात्यन्ताभाववत् इति वाक्यार्थो लभ्यते। सकलदृश्यतादात्म्येन प्रतीयमानं यत् ब्रह्म तत् एकमेवाद्वितीयम् इत्युक्ते द्वैतात्यन्ताभाववत् इत्यर्थः श्रुतिवाक्यात् लभ्यते। तर्हि श्रुति किं करोति? प्रथमतः प्रपञ्चस्य प्रसक्तिं ब्रह्मणि सम्पाद्य अनन्तरं तद् अत्यन्ताभावं बोधयति। अत्यन्ताभावं कीदृशं बोधयति? तद् ब्रह्म प्रपञ्चात्यन्ताभाववत् इत्येवं बोधयति। तर्हि प्रपञ्चात्यन्ताभाव विशिष्टं ब्रह्म बोधयति। अनन्तरं तादृश प्रपञ्चात्यन्ताभाव उपलक्षिते ब्रह्मणि वाक्यार्थस्य बोधस्य पर्यवसानं भवति इत्येवम् अस्माभिः शास्त्रीयया प्रक्रियया निरूप्यते। एवञ्च इत्थम् अस्य प्रथमपङ्क्तेः अर्थः वक्तव्यः। एवञ्च किं जातं? यस्मात् कस्माच्चिदपि उपनिषद्वाक्यात् अद्वैतसिद्धिर्भवति। अद्वैतसिद्धिर्भवति इत्युक्ते द्वैताभाव उपलक्षित निर्विकल्पक ब्रह्म निश्चयो भवति। तत्र सर्वत्र तादृश निश्चयात् पूर्वं द्वैतमिथ्यात्व निश्चयो वर्तते। शब्दान्तरेण उच्यते चेत् द्वैतमिथ्यात्व निश्चयं कृत्वा एव अनन्तरं विशिष्ट निश्चयं कृत्वा एव द्वैत भाव उपलक्षित निर्विकल्पक ब्रह्म निश्चयं करोति, जनयति। एकैकमपि उपनिषद्वाक्यम्, एकैकं नाम यत्र द्वैत मिथ्यात्वम् उपदिश्यते तत्र सर्वत्र अद्वैत सिद्धिं सिद्धौ प्रमाणभूतानि यानि वाक्यानि तानि सर्वाण्यपि वाक्यानि इत्थमेव प्रवर्तन्ते इति वाक्यार्थः। एवञ्च यत्र यत्र अद्वैत सिद्धिः तत्र सर्वत्र ततः पूर्वं द्वैत मिथ्यात्व निश्चयो वर्तते। वर्तते इत्युक्ते यत् वाक्यम् अद्वैत सिद्धि तात्पर्यकम्, द्वैताभावोपलक्षित निर्विकल्पक ब्रह्म निश्चयं कर्तुं प्रवृत्तं, तत् सर्वमपि वेदान्तवाक्यं ततः पूर्वं द्वैतस्य मिथ्यात्वं बोधयित्वैव अद्वैत सिद्धिं सम्पादयति इत्येवं अत्र वाक्यार्थो वक्तव्यः इति ब्रह्मानंद स्वामिभिः उपदिष्टरीत्या इत्थमुक्तम्। इदानीं यदि एतावान् अर्थः यैः बुद्धौ स्थापयितुं न शक्यते तैः सामान्यतः अर्थः तद्वा अवगन्तव्यम् इति अहं सूचयामि। ये तर्कशास्त्रे अभ्यासवन्तः तैः इत्थं वाक्यार्थः अवगन्तव्यः। तदेव उक्तं तत्र अद्वैतसिद्धेर्द्वैतमिथ्यात्वसिद्धिपूर्वकत्वात् द्वैतमिथ्यात्वमेव प्रथमम् उपपादनीयम्। उपपादनं कर्तव्यम् इत्युक्तं द्वैतमिथ्यात्वं प्रथमतः उपपादनीयम्। उपपादनं च कथं कर्तव्यम् इत्युक्ते उपपादनं च स्वपक्षसाधन परपक्षनिराकरणाभ्यां भवति इति तदुभयं वादजल्पवितण्डानाम् अन्यतमां कथाम् आश्रित्य सम्पादनीयम् इत्यस्ति। अत्र वाक्यार्थः सरलः। उपपादनं क्रियते इत्यस्य कोऽर्थः? केवलं द्वैतं मिथ्या इति कथनमात्रेण उपपादनं न भवति। तत्र उपपत्तिर्वक्तव्या। उपपत्तिर्नाम युक्ति। कया कया युक्त्या इदं समर्थनीयम्। अत्र प्रतिपक्षिणां चोद्यानि अभिमुखीकर्तव्यानि, तस्य सर्वस्यापि उत्तराणि वक्तव्यानि। केवलं स्वयमेव स्वगोष्ठ्याम् उपविश्य अद्वैतसिद्धिः अद्वैतं निश्चितम् इति कथनेन प्रयोजनं नास्ति। यतः परेषां प्रश्नानां समाधानार्थं यत्नः कर्तव्यः। तदानीम्
उपपादनं कर्तव्यं भवति। अतः उपपादनं स्वपक्षसाधनपरपक्षनिराकरणाभ्यां भवति। स्वपक्षसाधनमपि कर्तव्यं, परपक्षस्य निराकरणमपि कर्तव्यं। परपक्षः किमर्थं निराक्रियते? न तु परविद्वेषकरणाय इत्येतत् सर्वं गुरुचरणैः ह्यः उक्तं। परविद्वेषकरणाय न। यदि परपक्षः निराकर्तुं त्वया न शक्यते तर्हि तव अद्वैतनिश्चयो न जातः इत्येव अर्थः। परेण सह कोलाहलः कर्तव्यः इति न, स्वस्य अन्तः निश्चयः अपेक्षते। किमर्थं तत् न स्वीक्रियते अस्माभिः, तत्र कः दोषः इति यावत्पर्यन्तं न ज्ञायते तावत्पर्यन्तम् अद्वैते एव उपनिषद्वाक्यानां तात्पर्यम् इति तु न अवगन्तुं शक्यते, नैव अवगतम् इत्येव अर्थः। तस्मात् स्वपक्षसाधन परपक्षनिराकरणाभ्याम् एतदुभयं भवति, एतद्भवति इति कृत्वा तदुभयं नाम स्वपक्षसाधनं परपक्षनिराकरणम् इत्येतदुभयं वादजल्पवितण्डानाम् अन्यतमां कथाम् आश्रित्य सम्पादनीयम्। वादकथया वा जल्पकथया वा वितण्डया वा इदं सम्पादनीयं। सम्पादनीयं नाम कर्तव्यम् इत्यर्थः। तत्र कथात्रयमपि उपयुज्यते। वादकथा नाम का? गुरुशिष्याभ्यां तत्त्वबुभुत्सु कथा वादः। कथा इति शब्दस्य प्रथमतः कः अर्थः? कथा इत्युक्ते आख्यायिका इत्यर्थो न। कथा नाम कः? का? नानावक्तृपूर्वकः पूर्वपक्ष उत्तरपक्षक्रमेण जायमानः वाक्यसन्दर्भः, नानावक्तृकः वाक्यसन्दर्भः कथा इत्युच्यते। कश्चन प्रतिवादी भवति, कश्चन वादी भवति, मध्यस्थो भवति, सभ्याः भवन्ति, तन्मध्ये कश्चन विषयः विचार्यते, प्रमाणेन संशोध्यते। तत्र एकैकेन स्वस्वपक्षे प्रमाणं वक्तव्यं, प्रमाणयोः बलाबलविचारः कर्तव्यः। एवं रूपेण प्रवर्तमानो यः विचारः सः कथा इति शब्देन उच्यते। इयं कथा वादकथापि भवति। वादकथायां वादिप्रतिवादिनो भवति वा इत्युक्ते भवति, न भवति इति न। शिष्य एव विवादं करोति। गुरोः सकाशे गुरुणा यदुक्तं तन्नावगतं चेत् कथम् एवं भवितुमर्हति इति प्रष्टुं शिष्यस्य अधिकारो वर्तते। यद्यपि गुरुं जेतुं न पृच्छति, गुरुणा किमुक्तम् इति अवगन्तव्यं खलु। तदर्थं यद् गुरुणा उक्तं तदुपरि प्रष्टुं शक्यते। यावत्पर्यन्तं तस्य प्रश्नस्य समाधानं भवति तावत्पर्यन्तं वक्तव्यमेव गुरुणा, तदानीमेव तत्त्वनिर्णयो भवति। एवञ्च उद्देश्यं भिन्नं। गुरोः जयः न उद्देश्यं, किन्तु यदुक्तं तद् अवगन्तव्यमिति। तदर्थं प्रश्नप्रतिवचनसन्दर्भः तत्रापि भवति। यद्यपि मध्यस्थो न भवेत्, परन्तु प्रश्नप्रतिवचनसन्दर्भस्तु वादकथायामपि भवति। अनन्तरं जल्पकथायां तु भवत्येव। जल्पो नाम विजिगीषु कथा जल्पः। विजिगीषुः इत्युक्ते विजेतुमिच्छुः, अन्यस्य पराजयमिच्छति। अन्येन यदुक्तं तन्न इति तस्य पराजयं कृत्वा जयं प्राप्तुं यः इच्छति तत्र जायमानः वाक्यार्थविचारः जल्पकथा इत्युच्यते। अनन्तरं वितण्डा इत्युक्ते स्वपक्षस्थापनाहीना परपक्षनिराकरणमात्रपरा कथा वितण्डा इत्युच्यते। इत्युक्ते स्वपक्षस्य समर्थनं न क्रियते, परपक्षः निराक्रियते केवलं। तद् व्यर्थं खलु। केवलं परपक्षनिराकरणमात्रं कृत्वा किं प्रयोजनम् इति न। यदा परपक्षनिराकरणं क्रियते तदा अर्थात् स्वपक्षः साधितो भवति। यद्यपि स्वपक्षसाधनाय महान् उद्यमो न कृतः, न कोऽपि उद्यमः कृतः, परन्तु परपक्षस्य निराकरणे जाते अवशिष्टस्तु स्वपक्षे एव इति कृत्वा तस्य स्वीकारस्तु भवति इति। अत एव परपक्षनिराकरणं न भवति इति न, साक्षात् परपक्षनिराकरणाय यत्नो न क्रियते इत्येव। अत एव अत्र पङ्क्तिं पश्यतु। स्वपक्षसाधन परपक्षनिराकरणाभ्यामेव उपपादनं कर्तव्यं, तदुभयं वादजल्पवितण्डानाम् अन्यतमां कथाम् आश्रित्य भवति इत्युक्तं। तर्हि वादकथायां, जल्पकथायां, वितण्डाकथायां तिसृष्वपि कथासु एतद्द्वयमपि भवति इत्येव खलु उक्तं। स्वपक्षसाधनमपि भवति, परपक्षनिराकरणमपि भवति। एवञ्च वितण्डाकथायां परपक्षनिराकरणमेव भवति इति न। यद्यपि तस्य वाक्यप्रयोगः सभायां निरूपणं तु परपक्षनिराकरणाय एव भवति, स्वपक्षसाधनं सः विशिष्य न करोति, परन्तु स्वपक्षसाधनम् अर्थात् भवति। जल्पकथायां स्वपक्षोऽपि साधनीयः, परपक्षश्च निराकरणीयः। वादकथायामपि तथैव भवति।
यद्यपि परस्तु गुरुर्न भवति परन्तु अन्ये वादिनः परे भवन्त्येव तेषां पक्षाः निराकरणीयाः इत्येवं स्वपक्षसाधन परपक्षनिराकरणाभ्याम् उपपादनं भवति इति कृत्वा तदुभयं वादजल्पवितण्डानाम् अन्यतमां कथाम् आश्रित्य सम्पादनीयम् इत्युक्तम्। एतावता अद्य समयसमाप्तः इति उपरम्यते। अग्रे ग्रन्थभागः श्वः प्रभृति भविष्यति। श्रीगुरुभ्यो नमः। ओं तत्सत्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते